ओम धवलेश्वर देवाय नमः। प्रभु प्रथमं महादेव द्वितीयं महेश्वर तृतीये शंकर नामं चतुर्थे वृषभध्वज पञ्चमं कृतिवासञ्चं षष्ठे कामं नाशनं सप्तमं देवदेवस्य नीलकण्ठं तथाष्टमे नवमेश्वर नामं दशमं पार्वतीप्रियं रुद्रमेकादश नाम द्वादानि शिवद्वादश नामानि जपते भाग्यवान प्रभु संसार सुखी रखिय प्रभु जगतर कल्याण करिव। उतरी वनस्मतं नाना पुष्प मनोहरानंदे सौरभ्यं पुष्प कुदम तम समर्पयामि। ଧବଳମଣି କଳାକୁ ଧଳା କରିଛ ପ୍ରଭୁ, ବୈଶାଖ ମାସ ଶୁଭ ରବିବାରରେ କଲ୍ୟାଣ କରିବ। ସକଳ ଦାତା ଭକ୍ତା ଶ୍ରୋତାଙ୍କର ଶରୀର ସୁସ୍ଥ ରଖିବ। ସକଳ ଗୁଆବସା ଭକ୍ତଙ୍କ ମନବାଞ୍ଛା ପୂର୍ଣ୍ଣ କରିବ। ହେ ଠାକୁରେ, ଦୟା କରିବ ପ୍ରଭୁ। त्वमेव माताश्च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्व मम देव देव। ପ୍ରଭୁ, ନିସନ୍ତାନକୁ ସନ୍ତାନଟିଏ ଦେବ ପ୍ରଭୁ, ରୋଗିଣାକୁ ରୋଗମୁକ୍ତ କରିବ ବାବା। ନମ ଶିବାୟ।